सर्वमङ्गलम्। सन्त्वा नह्यामि पयसा घृतेन सन्त्वा नह्याम्यपः ओषधीभिरित्योषधीभिः सन्त्वा नह्यामि प्रजयाहम् प्रजयेति प्रजया अहमद्य सा दीक्षिता सनवो वाजमस्मे इत्यस्मे प्रैतो येतु ब्रह्मणस्पत्नी वेदिम् वर्णेन सीदत्विति सीदतु अहमनुगामिनी स्वे अनुगामिनीत्यनुगामिनी स्वे लोके विषा इहेतीह सुप्रजसस्त्वा सुप्रजस इति सुप्रजसः त्वा वयगुं सुपत्नीरिति सुपत्नीः उपसेदिम सेदिमेति सेदिम अग्ने सपत्नदम्भनमदभ्यासः सपत्नदम्भनमिति सपत्नदम्भनम् अदभ्यासो अदाभ्यमित्यदाभ्यम् इमं स्यामि वरुणस्य पाशय्यम् यमबध्नीत सविता सुकेतः सुकेत इति सुकेतः धातुश्च योनौ सुकृतस्य लोके सुकृतस्येति सुकृतस्य लोके स्योनम् मे सह पत्या करोमीति करोमि प्रेहि इत्युदेहि उदेह्यतस्य उदेहीत्युदेहि ऋतस्य वामीरनो अन्वग्निः अग्निस्ते नयत्वदितिः अदितिर्मध्यम् ददताम् रुद्रावसृष्टासि रुद्रावसृष्टेति रुद्रावसृष्टा असि युवा नाम हिगुंसेर्वसुभ्यः वसुभ्यो रुद्रेभ्यः वसुभ्य इति वसुभ्यः रुद्रेभ्य आदित्येभ्यो विश्वेभ्यः वः वो देवेभ्यः पन्नेजनीर्गृह्णामि पन्नेजनीरिति पद्नेजनीः गृह्णामि यज्ञाय
वः पन्नेजनीः पन्नेजनीः सादयामि पन्नेजनीरिति पत् नेजनीः सादयामि विश्वस्य विश्वस्य ते विश्वावतः विश्वावतो वृष्णियावतः विश्वावत इति विश्वावतः वृष्णियावतस्तव वृष्णियावत इति वृष्णियावतः तवाग्ने अग्ने वामीः वामीरनो अनुसन्दृशि सन्दृशि विश्वा सन्दृशीति सन्दृशि विश्वारेतागुंसि रेतागुंसि धिषीय धिषीयागन् अगन्देवान् देवान् यज्ञः यज्ञोनि देवीः देवीर्देवेभ्यः देवेभ्यो यज्ञम् यज्ञमशिषन् अशिषन्नस्मिन् अस्मिन् सुन्वति सुन्वति यजमाने यजमान आशिषः आशिषः स्वाहा कृताः आशिष इत्याशिषः स्वाहा कृताः समुद्रेष्ठाः स्वाहा कृता इति स्वाहा कृताः समुद्रेष्ठा गन्धर्वम् समुद्रेष्ठा इति समुद्रे स्थाः गन्धर्वमा आतिष्ठत तिष्ठतानो अन्वित्यनो पादस्य पत्मन् पत्मन्निडः इड ईडिताः ईडिता इति ईडिताः पषट्कारो वै पषट्कार इति पषट्कारः वै गायत्र्यै गायत्र्यै शिरः शिरोच्छिनत् अच्छिनत्तस्यै तस्यै रसः रसः परा परापतत् अपतत्सः स पृथिवीम् प्राविशत् अविशत्सः स खदिरः खदिरोऽभवत् अभवद्यस्य यस्य खादिरः खादिरः स्रुवः स्रुवो भवति भवति छन्दसाम् छन्दसामेव एव रसेन रसेनाव अवद्यति यदि सरसाः सरसास्य सरसा इति सरसाः अस्याहुतयः आहुतयो भवन्ति आहुतय इत्याहुतयः भवन्ति तृतीयस्यामितः इतो दिवि दिवि सोमः सोम आसीत् आसीत्तम् तम् गायत्री गायत्र्या आहरत् आहरत्तस्य तस्य पर्णम् पर्णमच्छिद्यत अच्छिद्यत तत्पर्णः पर्णोऽभवत् अभवत्तत् तत्पर्णस्य पर्णस्य पर्णत्वम् पर्णत्वं यस्य पर्णत्वमिति पर्णत्वम् यस्य पर्णमयी पर्णमयी जुहुः पर्णमयीति पर्णमयी जुहोर्भवति भवति सौम्याः सौम्या अस्याहुतयः आहुतयो भवन्ति आहुतय इत्याहुतयः भवन्ति जुषन्ते जुषन्तेऽस्य अस्य देवाः देवा आहुतिः आहुतिर्देवाः आहुतिरित्याहुतिः देवा वै वै ब्रह्मन् ब्रह्मण्नवदन्त अवदन्त तत्पर्णः पर्ण
उपाशृणोत् अशृणोत् सुश्रवाः सुश्रवा वै सुश्रवा इति सुश्रवाः वै नाम यस्य पर्णमयी जुहुः पर्णमयीति पर्णमयी जुहोर्भवति भवति न पापम् पापज्ञश्लोकम् श्लोकगम् शृणोति ब्रह्म वै पर्णः पर्णो विड्मरुतः मरुतोऽन्नम् अन्नम् विड्मारुतः मारुतोऽश्वत्थः अश्वत्थो यस्य पर्णमयी जुहुः पर्णमयीति पर्णमयी जुहोर्भवति भवत्याश्वत्थी उपभृद्ब्रह्मणा उपभृदित्युपभृद् ब्रह्मणैव एवान्नम् अवरुन्धे अथो ब्रह्म अथो इत्यथो ब्रह्मैव एव विश्यति अध्यूहति ऊहति राष्ट्रम् वै पर्णः पर्णो विडश्वत्थः अश्वत्थो यत्पर्णमयी जुहुः पर्णमयीति पर्णमयी जुहोर्भवति भवत्याश्वत्थी उपभृद्राष्ट्रम् उपभृदित्युपभृद् राष्ट्रमेव विश्यति अध्यूहति ऊहति प्रजापतिरिति प्रजापतिः वा अजुहोत्सा यत्राहुतिः प्रत्यतिष्ठत् आहुतिरित्याहुतिः प्रत्यतिष्ठत्ततः प्रत्यतिष्ठति प्रति अतिष्ठत् ततो विकङ्कतः विकङ्कत इति विकङ्कतः उदतिष्ठत् अतिष्ठत्ततः ततः प्रजा असृजत प्रजा इति प्रजाः असृजत यस्य वैकङ्कती ध्रुवा भवति प्रत्येव अस्याहुतयः आहुतयस्तिष्ठन्ति आहुतय इत्याहुतयः तिष्ठन्त्यथो अथो वित्यथो प्रैव एव जायत एतद्वै सृचागुं रूपं यस्यैव गुं रूपाः एव गुं रूपाः सृचः एव गुं रूपा इत्येवं रूपाः सृचो भवन्ति सर्वाण्येव एवैनम् येन गुं रूपाणि पशूनामुपतिष्ठन्ते तिष्ठन्तेन अपरूपमात्मन् अपरूपमित्यपरूपम् आत्मन् जायते इति जायते उपयाम गृहीतोऽसि उपयाम गृहीत इत्युपयाम गृहीतः असि प्रजापतये त्वा
प्रजापतय इति प्रजापतये त्वा ज्योतिष्मते ज्योतिष्मते ज्योतिष्मन्तम् ज्योतिष्मन्तम् गृह्णामि गृह्णामि दक्षाय दक्षाय दक्षवृधे दक्षवृधे रातम् दक्षवृध इति दक्षवृधे रातम् देवेभ्यः देवेभ्योऽग्निजिह्वेभ्यः अग्निजिह्वेभ्यस्त्वा अग्निजिह्वेभ्य इत्यग्निजिह्वेभ्यः त्वर्तायुभ्यः ऋतायुभ्य इन्द्रज्येष्ठेभ्यः ऋतायुभ्य इत्युतायुभ्यः इन्द्रज्येष्ठेभ्यो वरुणराजभ्यः इन्द्रज्येष्ठेभ्य इन्द्रज्येष्ठेभ्यः वरुणराजभ्यो वातापिभ्यः वरुणराजभ्य इति वरुणराजभ्यः वातापिभ्यः पर्जन्यात्मभ्यः वातापिभ्य इति वातापिभ्यः पर्जन्यात्मभ्यो दिवे पर्जन्यात्मभ्य इति पर्जन्यात्मभ्यः दिवे त्वान्तरिक्षाय अन्तरिक्षाय त्वा पृथिव्यै पृथिव्यै त्वाप अपेन्द्र इन्द्रद्विषतः द्विषतो मनः मनोप अपजिज्ञासतः जिज्ञासतो जहि जह्यप अपयः यो नः नो राधीयति अराधीयति तम् तञ्जहि जहि प्राणाय प्राणाय त्वा प्राणायेति प्राणाय त्वापानाय अपानाय त्वा अपानायेत्यपानाय त्वा व्यानाय व्यानाय त्वा व्यानायेति विअनाय त्वा सते सते त्वा त्वा सते असते त्वा त्वाभ्यः अभ्यस्त्वा अभ्य इत्यतेभ्यः औषधीभ्यः ओषधीभ्यो विश्वेभ्यः ओषधीभ्य इत्योषधीभ्यः विश्वेभ्यस्त्वा त्वा भूतेभ्यः भूतेभ्यो यतः यतः प्रजाः प्रजाखिद्राः प्रजा इति प्रजाः अखिद्रा अजायन्त अजायन्त तस्मै तस्मै त्वा त्वा प्रजापतये प्रजापतये विभूदावन्ने प्रजापतय इति प्रजापतये विभूदावन्ने ज्योतिष्मते विभूदावन्न इति विभूदावन्ने ज्योतिष्मते ज्योतिष्मन्तम् ज्योतिष्मन्तम् जुहोमि जुहोमीति जुहोमि याम् वै वा अध्वर्युः अध्वर्यश्च च यजमानः यजमानश्च च देवताम् देवतामन्तरितः अन्तरितस्तस्यै अन्तरित इत्यन्तः इतः तस्या आवृष्ट्येते वृष्ट्येते प्राजापत्यम् वृष्ट्येते इति वृष्ट्येते प्राजापत्यम् दधिग्रहम् प्राजापत्यमिति प्राजापत्यम् दधिग्रहम् गृह्णीयात् दधिग्रहमिति दधिग्रहम् गृह्णीयात् प्रजापतिः प्रजापतिः सर्वाः प्रजापतिरिति प्रजापतिः सर्वा देवताः देवता देवताभ्यः देवताभ्य एव निह्नुवाते ध्नुवाते ज्येष्ठः ध्नुवाते इति ध्नुवाते
अनुवाते ज्येष्ठो वै वा एषः एष ग्रहाणां यस्य यस्यैषः एष गृह्यते ज्यैष्ठ्यमेव एव गच्छति सर्वासां वै वा देवतानां रूपं यदेषः एष ग्रहो यस्यैषः एष गृह्यते सर्वाण्येव एवैनं रूपाणि पशूनामुपतिष्ठन्ते तिष्ठन्त उपयामगृहीतोऽसि उपयामगृहीत इत्युपयामगृहीतः असि प्रजापतये त्वा प्रजापतय इति प्रजापतये त्वा ज्योतिष्मते ज्योतिष्मन्तम् गृह्णामीति इत्याह आह ज्योतिरेव एवैनं समानानां करोत्यग्निजिह्वेभ्यस्त्वा अग्निजिह्वेभ्य इत्यग्निजिह्वेभ्यः ऋतायुभ्यः इत्यृतायुभ्यः इत्याह आहैतावतीः एतावतीर्वै देवतास्ताभ्यः ताभ्य एवैनं सर्वाभ्यो गृह्णात्यप अपेन्द्र द्विषतो मन इति इत्याह आह भ्रातृव्यापनुत्यै प्राणाय भ्रातृव्यापनुत्यै प्राणाय त्वा प्राणायेति प्राणाय वापानाय अपानाय त्वा अपानायेत्यपानाय त्वेति इत्याह आह प्राणानेव प्राणानिति प्राणान् एव यजमाने दधाति तस्मै त्वा प्रजापतये विभूदावन्ने प्रजापतय इति प्रजापतये विभूदावन्ने ज्योतिष्मते विभूदावन्न इति विभूदावन्ने ज्योतिष्मते ज्योतिष्मन्तम् जुहोमीति इत्याह आह प्रजापतिः सर्वाः प्रजापतिरिति प्रजापतिः सर्वा देवताः सर्वाभ्यः एवैनं देवताभ्यो जुहोत्याज्यग्रहम् गृह्णीयात् आज्यग्रहमित्याज्यग्रहम् गृह्णीयात् तेजस्कामस्य तेजस्कामस्येति तेजः कामस्य तेजो वै आज्यम् तेजस्वेव भवति सोमग्रहम् गृह्णीयात्
सोमग्रहमिति सोमग्रहम् गृह्णीयात् ब्रह्मवर्चसकामस्य ब्रह्मवर्चसकामस्य ब्रह्मवर्चसम् ब्रह्मवर्चसकामस्येति ब्रह्मवर्चसकामस्य ब्रह्मवर्चसम् वै ब्रह्मवर्चसमिति ब्रह्मवर्चसम् वै सोमः सोमो ब्रह्मवर्चसी ब्रह्मवर्चस्येह ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति दधिग्रहम् दधिग्रहम् गृह्णीयात् दधिग्रहमिति दधिग्रहम् गृह्णीयात् पशुकामस्य पशुकामस्येति पशुकामस्य ऊर्ध्वै वै दध्योर्पशवः पशव ऊर्जा ऊर्जैव एवास्मै अस्मा ऊर्जम् पशूनव अवरुन्धे रुन्धनिति रुन्धे त्वे क्रतुम् त्वे इति त्वे क्रतुमपि वृञ्जन्ति विश्वे यदेते एते त्रिर्भवन्ति भवन्त्यूमाः स्वादो स्वादीयः स्वादुना सृजासम् समतः अत ऊषु सुमधु मधुनाभियोधि योधि उपयामगृहीतोऽसि उपयामगृहीत इत्युपयाम गृहीतः असि प्रजापतये त्वा प्रजापतय इति प्रजापतये त्वा जुष्टम् गृह्णाम्येषः एष ते योनिः प्रजापतये त्वा प्रजापतय इति प्रजापतये त्वेदित्वा प्राणग्रहान् गृह्णाति प्राणग्रहानिति प्राणग्रहान् गृह्णात्येतावद्वै वा अस्ति यावदेते ग्रहाः स्तोमाश्छन्दागुंसि पृष्ठानि दिशो यावदेव एवास्ति तदव अवरुन्धे ज्येष्ठा वै वा एतान् ब्राह्मणाः पुरा विदामक्रन् तस्मात् तेषाम् सर्वा दिशोऽभिजिताः अभिजिता अभूवन् अभिजिता इत्यभिजिताः अभूवन् यस्यैते एते गृह्यन्ते ज्यैष्ठ्यमेव गच्छत्यभिदिशः दिशो जयति पञ्च गृह्यन्ते पञ्चदिशः दिशः सर्वास्वेव एव दिक्षु ध्रुवन्ति नव गृह्यन्ते नवेति नव गृह्यन्ते नव वै पुरुषे प्राणानिति प्राणानेव
यजमानेषु यजमानेषु दधति प्रायणीये प्रायणीये च प्रायणीय इति प्रायणीये चोदयनीये उदयनीये च उदयनीय इत्युत अयनीये च गृह्यन्ते गृह्यन्ते प्राणाः प्राणा वै प्राणा इति प्राणाः वै प्राणग्रहाः प्राणग्रहाः प्राणैः प्राणग्रहा इति प्राणग्रहाः प्राणैरेव प्राणैरिति प्राणैः एव प्रयन्ति प्रयन्ति प्राणैः प्रयन्तीति प्रयन्ति प्राणैरुत् प्राणैरिति प्राणैः उद्यन्ति यन्ति दशमे दशमे हन् गृह्यन्ते गृह्यन्ते प्राणाः प्राणा वै प्राणा इति प्राणाः वै प्राणग्रहाः प्राणग्रहाः प्राणेभ्यः प्राणग्रहा इति प्राणग्रहाः प्राणेभ्यः खलु प्राणेभ्य इति प्राणेभ्यः खलु वै एतत् प्रजाः प्रजायन्ति प्रजा इति प्रजाः यन्ति यत् यद्वामदेव्यम् वामदेव्यं योनेः वामदेव्यमिति वामदेव्यं योनेश्च्यवदे च्यवदे दशमे दशमे अहन् वामदेव्यम् वामदेव्यं योनेः वामदेव्यमिति वामदेव्यं योनेश्च्यवदे च्यवदे यद्दशमे दशमे अहन् गृह्यन्ते गृह्यन्ते प्राणेभ्यः प्राणेभ्य एव प्राणेभ्य इति प्राणेभ्यः एव तत्प्रजाः प्रजा न प्रजा इति प्रजाः न यन्ति यन्तीति यन्ति प्रदेवम् देवम् देव्या देव्या धिया धिया भरता जातवेदसम् जातवेदसमिति जातवेदसम् हव्यानः नो वक्षत् वक्षदानुषक् आनुषगित्यानुषक् अयमो पुष्यः स्य प्रदेवयुः देवयुर्होता देवयुरिति देवयुः होता यज्ञाय यज्ञाय नीयते नीयत इति नीयते रथो नयोः योरभिवृतः अभिवृतो घृणीवान् अभिवृत इत्यभिवृतः घृणीवान् चेतति चेतति त्मना मनेतित्मना अयमग्निः अग्निरुरुष्यति रुष्यत्यमृतात् अमृतादिव इव जन्मनः जन्मन इति जन्मनः सहसश्चित् चित्सहीयान् सहीयान् देवः देवो जीवातवे जीवातवे कृतः कृत इति कृतः इडायास्वा त्वा पदे पदे वयम् वयन्नाभा नाभा पृथिव्याः पृथिव्याधि अधीत्यधि जातवेदोनि जातवेद इति जातवेदः निधीमहि धीमह्यग्ने अग्ने हव्याय हव्याय वोढवे वोढवदिति वोढवे अग्ने विश्वेभिः विश्वेभिः स्वनीक स्वनीकदेवैः स्वनीकेति सोऽनीक देवैरूर्णावन्तम्
ऊर्णावन्तम् प्रथमः ऊर्णावन्तमित्यूर्णावन्तम् प्रथमः सीदयोनिम् योनिमिति योनिम् कुलायिनम् घृतवन्तम् सवित्रे घृतवन्तमिति घृतवन्तम् सवित्रे यज्ञम् नय यजमानाय साधु साध्विति साधु सीदहोतः होतस्वे स लोके चिकित्वान् साधय यज्ञम् सुकृतस्य योनौ सुकृतस्येति सुकृतस्य योनाविति योनौ देवावीरिति देवावीः देवान् हविषा यजास्यग्ने अग्ने बृहद्यजमाने वयोधाः धा इति धाः निहोता होतृषदने विदानः होतृषदन इति होतृसदने विदानस्त्वेषः त्वेषो दीदिवागुम् असदत् सुदक्ष इति सुरक्षः अदब्धव्रतप्रमतिर्वसिष्ठः अदब्धव्रतप्रमतिरित्यदब्धव्रतप्रमतिः वसिष्ठः सहस्रम्भरः शुचिजिह्वः सहस्रम्भर इति सहस्रम्भरः शुचिजिह्वो अग्निः शुचिजिह्वजिति शुचिजिह्वः अग्निरित्यग्निः त्वम् दूतस्त्वम् त्वमो पुनः नः परस्पास्त्वम् परस्पा इति परः त्वम् वस्यः वृषभः प्रणेतेति प्रणेता अग्ने तोकस्य नः नस्तने तने तनूनामप्रयुच्छन्निद्यत् अप्रयुच्छन्नित्यप्रयुच्छन् दीद्यद्बोधि गोपा इति गोपाः अभित्वा त्वादेव सवितरीशानम् भार्याणामिति भार्याणाम् सदावन् भागमीमहे ईमह इतीमहे महेद्योः पृथिवी च न इमं यज्ञम् विमिक्षतामिति विमिक्षताम् विवृतान्नः नो भरीमभिः त्वामग्ने पुष्करादधि अथर्वाणिः निरमन्थत अमन्थतेत्यमन्थत मूर्ध्वा विश्वस्य वाघतः वाघत इति वाघतः तमो उत्वा दध्यम् ऋषिः पुत्र ईथे अथर्वणः इत्यथर्वणः वृत्रहणम् वृत्रहणमिति वृत्रहणम् पुरन्दरमिति पुरन्दरम् तमो उत्वा पाथ्यौ वृषासम् समीधे ईथे दस्युहन्तममिति दस्योहन्तमम् धनञ्जयम् रणे धनञ्जयमिति धनञ्जयम् रणे इति रणे उत ब्रुवन्तु जन्तवः उदग्निः अग्निर्वृत्रः जनि वृत्रहेति वृत्रः अजनीत्यजनि धनञ्जयो रणे धनञ्जय इति धनञ्जयः रणे इति रणे आयम् यगुम् हस्तेन न खादिनम् शिशुम् जातम् न बिभ्रति विशामग्निम् अग्निग्स्वध्वरम्
स्वध्वरमिति सो अध्वरम् प्रदेवम् देवम् देववीतये देववीतये भरत देववीतये इति देववीतये भरता वसुवित्तमम् वसुवित्तममिति वसुवित्तमम् आस्वे स्वे योनौ निषीदतु सीदत्विति सीदतु जातम् जातम् जातवेदसि जातवेदसि प्रियम् जातवेदसीति जातवेदसि प्रियगम् शिशीत शिशीतातिथिम् अतिथिमित्यतिथिम् स्योन आ गृहपतिम् गृहपतिमिति गृहपतिम् अग्निनाग्निः अग्निः समिध्यते इध्यते कविः कविर्गृहपतिः गृहपतिर्युवा गृहपतिरिति गृहपतिः युवेति युवा हव्यवाज्जुह्वास्यः हव्यवानिति हव्यवाट् जुह्वास्य इति जुह्वास्यः त्वगम् हि ह्यग्ने अग्ने अग्निना विप्रः विप्रो विप्रेण सन् सदा सतेति सदा सखा सख्या समिध्यसे समिध्यस इति समिध्यसे तम् मर्जयन्त सुक्रतुम् पुरो यावानम् सुक्रतुमिति सुक्रतुम् पुरो यावानमाजिषु पुरो यावानमिति पुरः यावानम् राजिष्वित्याजिषु स्वेषु क्षयेषु वाजिनमिति वाजिनम् यज्ञेन यज्ञमयजन्त अयजन्त देवास्तानि धर्माणि प्रथमान्यासन् आसन्नित्यासन् तेह नाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः श्रियकान्ताय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ